पृथिव्यासौरादेताक्षागतरेण दुग्धा यो अक्रंद सलिलम् हित्वा योनिम् कृत्वा त्रिभुजम् सजानः वत्सः कामदुघो विराजः स गुहा चक्रे धम्मः पराजैः यानित्री विभिन्ति वेगाम् चतुर्थम् निरग्निवाचम् ब्रह्मेण निर्यात्तपसा विमर्शन्यस्मिन्नेकम् युज्यते यस्मिन्नेकम् बृहतः परिणामानिषष्ठात् पञ्चाधिनिर्मिता बृहद्बृहत्या निर्मितम् कुतोऽधि बृहदीरिता बृहती परिमात्रा जा मातुर्मात्राधिनिर्मिता मायाः जज्ञे मायाः मायाया मातले परि वैश्वातरस्य प्रतिमापरिज्ञोर्याभन्द्रोदशीव बाधेन अग्निः ततः षष्ठा दामुतोः यन्तिस्तो वा उदितौ यन्त्यपि षष्ठमन्नाः षट्वाः पृच्छा परिषदः कस्य पेवेत्त्वम् युक्तम् यो युक्षे योग्यम् च विराजमाहुर्ब्रह्मणः पितरम् तान्नो विधेयतिथा सखिभ्यः याम् प्रच्युतामनोयज्ञा प्रच्यवन्तमुपतिष्ठम् तमुपतिष्ठमाना यस्याः व्रते प्रथवे यक्षवेदधिता विराणेषणः परदेव्योः मन् अपप्राणेति प्राणेन प्राणतीनाम् विराट् स्वराजमभ्येति पश्चात् विश्वम् मृशन्तेमभिरोः माम् विराजम् पश्यन्ते पश्यन्तेनाम् को विराजोः मिथुरत्वम् प्रवेदकरतोऽन्कौकल्पस्याः क्रमान् को अस्या कथिधा विदुग्धान् को अस्याधाम कथिधाव्यष्टेः इयमेव सादा प्रथमाव्योच्छदास्तितराधुदरति प्रविष्टा महान्तो अस्याम् महिमानो अन्तर्वधूर्जीगायनव गजनित्रे छन्दः पक्षे उषधा देवीशाने समानयो निमनुसञ्चरेते सूर्यपत्री सञ्चरतः प्रजानती केतुमतिः अजरे भूरिरेतथा ऋतस्य पन्था मनो तिस्रा गुस्त्रयोः घर्मानुरेधागोः प्रजामेकाजम् मत्योर्जमेकाः राष्ट्रमेकाः रक्षति देवयूनाम् अग्निशो महावदधुर्जातुरीनादीर्यज्ञस्य पक्षावृषयः कल्पयन्तः गायत्रीम् त्रिष्टुभम् जगदीमनुष्टुभम् बृहदर्गे यजमानाय स्वराभरन्ति पञ्चव्यस्तेन पञ्चरोहाकाम् पञ्चनाम् नियमितवोपञ्च पञ्चदिश पञ्चदशेन क्लुप्तास्तादेकमूर्ध्रीरभिलोकमेकम् षड्जाता भूताः प्रथमजर्दश षडुसामाषडहम्बहन्ति षड्योगम् श्रीरमनुसामसाम षडाः हृद्यावाः पृथिवी षडुर्वेः षडाहुश्चेतान् षडो मास उष्णानुतन्नोः ब्रूतरजयोतिरिक्तः सप्तसु पर्णा कवचो निषेतुः सप्तच्छन्दाम् षडो सप्तदीक्षाः सप्त होमाः समिधोः सप्तमधोनिसप्तर्दवोः सप्त सप्ताज्याः नेपरीभूतमाः यन्ताः सप्त गृद्रा इति शुश्रुमा वयम् सप्तच्छन्दान्यो अन्यस्मिन् मध्यार्पितानि कथम् स्तोमा प्रतिष्ठन्ति तेषु तानि स्तोमेषु कथमार्पितानि कथम् गाहायज्ञे निवृतम् याप कथम् द्रष्टः पञ्चदशेन कल्पते त्रयस्त्रिंशेन जगति कथमनुष्टुः कथमेकविंशः अष्टजाता भूता प्रथमजर्दस्याष्टेम् धर्तिजो दैव्याय अष्टयोः निरनीति अष्टपुत्राष्टमे रात्रिमभिगम्यमेति इत्थम् श्रेजो मन्यमाने तमागमम् युष्माकम् सख्ये अहमस्मि सेवा समारजम् आक्रतोरस्ति वः शिवः समः सर्वाः सञ्चरति प्रजानम्
अष्टेन्द्रस्य दशयमस्येणाम् सप्त सप्त यथा अपमानुष्यानोषधेस्तामुपन्नानुषे केवलेन्द्राय दुहे दृष्टिर्वशम् पीयूषम् प्रथयम् दुहाराम् अथा तत्पयश्चतुरश्चतुर्धा देवान्मनुष्या मुदामकाशिताः यक्षम् पृथिव्यामेकमृते कर्तुःकतमोनुसः एको गौरेकरेकर्षिरेकम् धामेकदाशिताः यक्षम् पृथिव्यामेकमृते कर्तुम् नातिरिच्यते विराड्वा इदमग्रयाधीत् तस्याः जाताः सर्वमभिभेदिदमेवेदम् भविष्यति सोदक्रामत्साह वनीलेन्यक्रामत् यन्त्यस्य देवादेवहोदिम् प्रियो देवानाम् भाजियरेवम् वेद सोदक्रामत्सा दक्षिणाग्रोऽन्यक्रामत् यद्यर्गो दक्षिणीयो वासतेजो भवधियरेवम् वेद सोदक्रामत्सा सभायान्यक्रामत् यन्त्यस्य सभाम् सभ्यो भवधियरेवम् वेद सोदक्रामत्सा समेतौन्यक्रामत् यन्त्यस्य समेतिम् सामित्यो भवति यदेवम् वेद सोदक्रामत्सा मन्त्रणेऽन्यक्रामत् यन्त्यस्यामन्त्रणमामन्त्रणीयो भवति यदेवम् वेद सोदक्रामत्सान्तरिक्षे चतुर्धा विक्रान्ता तिष्ठत् ताम् देव मनुष्याः ब्रुवर्णिजमेव तद्वेदय उभजीवे वेमामुवर्मयामः इति तामुपाद्वयन्ता ऊर्जये हि स्वधरे हि सूर्दये हि राहवत्ये हि तस्या इन्द्रो वत्साभिर्गायत्र्यभिधान्यप्रबोधाः बृहच्च रन्धरञ्जग्नोस्तनामास्ताहम् यज्ञायज्ञिरम् च वामदेव्यम् जग्नो ओषधीरेव रथन्तरेण देवादुग्रन्दजो बृहता अवो वामदेव्येन यज्ञै यज्ञायज्ञिरेण ओषधीरेवास्मैरन्दो देव्यजो बृहत् अपो वामदेव्यै यज्ञै यज्ञायज्ञिजय्यदेवम् वेद सोदक्रामत्सा वनस्पतीनागच्छत्ताम् वनस्पतयो नृत सा संवत्सरे समभवत् तस्माद्वनस्पतीनाम् संवत्सरे लग्नमपि रोहति पृच्छते स्याप्रीयो भ्रातृव्योजदेवम् वेद सोदक्रामत्सा पित्रेणागच्छत्ताम् वितरोग्नदयसा मासि समभवत् तस्मात् पितृभ्यो मास्युपमास्यन्दति प्रपितृयाणम् पन्थाम् जानादिजदेवम् वेद सोदक्रामत्सा देवानागच्छत्ताम् देवाग्नदयसार्धमासे समभवत् तस्माद्देवेभ्योऽर्धमासे वषट्कुर्वन्ति प्रदेवजानम् पन्थाहम् जानातिजदेवम् वेद सोदक्रामत्सा मनुष्यागच्छत्ताम् मनुष्याग्नदयसा सद्यः समभवत् तस्माहम् मनुष्ये ब्रवर्यन्त्यमास्य गृहे हरन्ति यदेवम् वेद सोदक्रामत्सा सूरानागच्छत्तामसूरा उपाह्वयम् रमायये तस्याः विरोचनष्ट्रार्हाजिर्वत्साधीनयस्पात्रम् पात्रम् ताम् विमूर्धान्योक्ताम् मायामेवाधोद ताम् मायामसूरा उपजीवन्त्युमजीवनीयो एवम् वेद सोदक्रामत्सा मित्रेणागच्छत्ताम् वितर उपाह्वयम् तस्वधयेति तस्याः यमो राजा वत्सादीन्द्रजलपात्रम् पात्रम् तामन्तकोमार्जवोधोक्ताम् स्वधामेवाधोग ताम् स्वधाम् पितर उपजीवन्त्युपजीवनीयो भवति जने
यदा सोदक्रामत्सा मनुष्यागछत्ताम् मनुष्या उपाह्वयन्ते रामत्सेरीति तस्यामनुर्वैव स्मतो वत्सासीत् पृथिवी मात्रम् ताम् कृषिः वैन्यो धोक्ताम् कृषिम् च सस्यम् च धोक् ते कृषिम् च सस्यम् च मनुष्याः उपजीवन्ति कृष्णराधिरुपजीवनीतो भवति एवम् वेद सोदक्रामत्सा सप्त ऋषीनागच्छत्ताम् सप्त ऋषयमुपाह्वयन्त ब्रह्मन् मत्तेः तस्या सोमो राजा मत्सासीक्षन्तः पात्रम् ताम् बृहस्पतीनाम्यरोधोक्ताम् ब्रह्म च तपश्चाधोक् तद्ब्रह्म च तपश्च सप्त ऋषयोपजीवन्द्रह्मवत्सस्योपजीवनीयो भवति च एवम् वेद सोदक्रामत्सा देवानागच्छत्ताम् देवा उपाह्वयन्तोर्जयेति तस्याइन्द्रो वत्साधीच्छमसः पात्रम् ताम् देवस्तावितादोक्तामूर्जामेवाधोग् तामूर्जाम् देव उपजीवन्त्युपजीवनीयो भवति य एवम् वेद सोदक्रामत्सा गन्धर्वाप्सरसागच्छत्ताम् गन्धर्वाप्सरस उपाह्वयन्त पुण्यगन्धरेति तस्याश्चित्ररथः सौर्यवत्स सोमत्सासीत् पुष्करवर्णम् पात्रम् ताम् वसूरजः सौर्यवत्सोऽधोक्ताम् पुण्यमेव गन्धमधोग् तम् पुण्यम् गन्धम् गन्धर्वाप्सरस उपजीवन्ति पुण्यगन्धिरुपजीवनीयो भवति च एवम् वेद सोदक्रामत्सेतरजनानागच्छत्तामीतरजनावाग्वयन्तधिरोधरेति तस्याः कुबेरो वैष्णवेणो वत्सासी नाम पात्रम् पात्रम् ताम्रजतनाभिः कावेरगोधोक्ताम् तिरोधामेवाधोग ताम् तिरोधामीतरजनावजीवन्ति निरोधत्ते सर्वम् पाप्मानमुपजीवनीयो भवति एवम् वेद सोदक्रामत्सा सर्वागच्छत्ताम् सर्वा उपाह्वयन् न विषयमत्येहीरि तस्यास्तक्षरो वैशालेजो मत्सासीनलाभुपात्रम् पात्रम् ताम् धृतराष्ट्रैयावतोऽधोक्ताम् विषमेवाधोग तद्विषम् सर्वा उपजीवन्त्युपजीवनीयो भवति एवम् वेद तद्यस्मादेवम् विदुषेलाभूनाभिषिञ्चेत् प्रत्याहन्यात् न च प्रत्याहन्यान्मनसात्त्वा प्रत्याहन्मीति प्रत्याहन्यात् यत्प्रत्याहन्ति विषमेव तत्प्रत्याहन्ति विषमेवास्याप्रियम् भ्रातृमनुविषिच्यते एवम् वेद ॐ इति अष्टमम् काण्डम् समाप्तम् अथ नवमम् काण्डम् ॐ दिवस्पृथिव्यान्तरिक्षात् समुद्रादग्नेर्वातान्मधुकशाहिजज्ञे ताम् चायत्वामृतम् वसानाम् हृद्भिप्रजा प्रतिनन्दन्ति सर्वाः महत्वजो विश्वरूपमस्याः समुद्रस्य त्वोतरेत आहो यत ऐति मधुकशालवाणाय प्राणस्तदमृतम् निविष्टम् पश्यन्त्यस्याश्चरितम् पृथिव्याम् रथम् नरो बहुधामिमाम् समानाः अग्नेर्वातान् मधुकशाभिजज्ञे मरुताः मङ्गलानप्तिः माता नित्यानाम् निहिता वसूनाम् प्राणः प्रजानाः ममृतस्येनाभिः हिरण्यवर्णा मधुकशा घृता देहि महाम् गर्भश्चरति मर्देषु मधोकशाः मजनयन्द्रदेवास्तस्या गर्भो अभवद्विश्वरूपः सञ्जातम् दरुणम् विवर्ति माता स जातो विश्वाभुवना विचष्टे कस्तम् प्रवेद कबुदम् चेदयोस्याहृतः कलशः सोमयधारो अक्षीतः ब्रह्मासु मेधाः सोऽस्मिन् मदेता
सतौ प्रवेद सौतौ चीकेतयामस्यास्तनौ सहस्रधारावक्षीतौ ऊर्जम् दुहाते अनवस्फुरन्तौ हिङ्करिक्रतीव्रतीवरोधा उच्चैर्घोषाभ्येदिदाम् व्रतम् त्रीन् धर्मानविवाहवसानामिमातिमायुम् भजते पयोभिः यामाभिनामुपशीलन्त्यावर्षाग्परावृषभारे स्वराजाः ते वर्षम् दिते वर्षजन्दिते काममोज्जमावाः स्तनयित्रस्ते वाक्प्रजापते विषाशस्तम् शिवशिभोम्यामधि अग्नेर्माता मधुकषाहि यज्ञे मरुताः मुग्रारप्तिः यथातः समये अश्विनोर्भवति प्रियः एवामे अश्विनावर्ज आत्मनि ध्रियता यथा सोमो विरेन्द्राज्ञोर्भवति प्रियः एवाम इन्द्राग्निवर्ज आत्मनि ध्रियता यथा सोमस्तृतीरे सवर्णगुणाम् भवति प्रियः एवाम विभवो वर्ज आत्मनि ध्रियताम् मधुजनिधीर मधुवंशिधीर पयस्वानग्नागमन्तम् मासम् सृजवर्चसा सम्माग्नेवर्चसा सृजसम् प्रजजा समायुषा विद्युर्मे अस्य देवा इन्द्रो विद्यात् सह ऋषिभिः यथा मधु मधुकृतः सम्भरन्ति मधावधि एवा मे अश्विनावर्च आत्मनि ध्रियता यथा मक्षा इदम् मधु न्यञ्जन्ति मधावधि एवा मे अश्विनावर्चस्तेजोबलमोजश्च ध्रियता यद्गिरिषु पर्वतेषु गोऽश्वश्वेषु जन्मधु सुरायाम् शिक्ष्यमानायाम् यत्र मधुकर्मणि अश्विनासारखेण वा मधुनाङ्गम् शुभस्वनि यथा वर्चस्वतीम् वाच मावनाजनाम् स्तनयत्रस्ते वाक्प्रजापते विषासुष्मम् क्षिपसि भूम्याहम् दिवि ताम् वशभवजीवन्ति सर्वे तेनोशेषमूर्जम् विपर्ति पृथिवीदण्डोऽन्तरिक्षम् गर्भोद्योः कषाः विद्युत्प्रकशो हिरण्यनोः बिन्दुः यो विकषाः याः सप्तमधो निवेद मधुमान् भवति ब्राह्मणश्च राजश्च व्रीहिश्च नमश्च मधुसप्तमान् मधुमान् भवति मधुमदस्याहार्यम् भवति मधुमतो लोकाञ्जयति जडेवम् वेद यद्येन्द्रेस्तनजति प्रजापतिरेव प्रजाभ्यः प्रादुर्भवति तस्मात् प्राचीनोपतीतस्तिष्ठे प्रजापते नो माबुध्यस्ते अन्वेनम् प्रजा अनु प्रजापतिर्बुध्यते एवम् वेद सपत्रहनविषभम् घृतेन कामम् शिक्षाभिषाज्येन नीते सपत्नान्मम पादरक्तमभिष्टोतो महता वीर्येण यन्मे मनसो न प्रियम् न चक्षुषो यन्मे मभस्तिनाभिनन्दति तद्दुष्वप्नम् प्रति मुञ्चामि सपत्ने कामम् स्तुत्तोदहम् भीदेयम् दुष्स्वप्नम् कामदुरितम् च कामा प्रजस्तामस्मरतामवर्त्यम् उग्रजीशाः न प्रतिमुञ्चतस्मिन्यो अस्मभ्यमम् घोरणादिचित्सात् नुदस्व काम प्रणुदस्व कामावर्त्यम् यन्तु ममाय सपत्राः तेषाम् नृत्तानामधमांशग्ने वास्तु निर्दहत्वम् सा ते कामदुषिकाधेनरुच्यते कामाहुर्वादम् कमयो विराजम् पशवो जीवनमृणत्तो कामस्येन्द्रस्य वरुणस्य राज्ञो विष्णोर्बलेन सवितः समेन अग्नेर्होत्रेण प्रणोदे सपत्नान् शम्बीवनामुदयचेतुधीराः अध्यक्षो वाजीव काम उग्रकृणोतुमज्ञवसपत्रमेव विश्वे देवा मम नाथम् भवन्तु सर्वे देवाः वयमायन्तु महिमाम्
यदवाज्यम् यदवज्जुषाणाः कामज्येष्ठादिहमादयध्वम् कृण्वन्तो मह्यमसपत्नमेव इन्द्राग्नेयामसरथम् यभोत्तारेः सपत्नान्मम पादयाथ तेषाम् वन्दानामधमादमांशग्नेवास्तोऽन्यनुनिर्दहत्वम् जहित्वम् काम मम ये सपत्नाः अन्धातमाम् शवपादयीनान्द्रियारसास्तन्तु सर्वे मालेयीदुषःकतमच्चनाः अवधेत् कामो मम ये सपत्नाः गुरुल्लोकमकरम् मह्य मेधतम् मह्यम् नवन्ताम् प्रतिषष्टत स्लो मह्यम् चतुर्वीर्घृतमावहन्तो ते धराम् च प्रप्लवन्ताम् छिन्नानौरीमबन्धनात् न सायकप्रणुक्तानाम् पुनरस्ति निवर्तनम् आज्ञयमरिन्द्रो यवः सोमो यवः यवयावाः नो देवायाः वयन्त्रेण असर्ववीरश्चरतु प्रणुक्तो मित्राणाम् परिवर्या आस्वाः उत पृथिव्यामवस्यम् विद्युत उग्रो देवः प्रमृणत्सपत्राः च्युतादेयम् बृहत्यच्युतादविद्युद्विभक्तिस्तयत्रोऽंशर्वान् उद्यन्नादित्यो द्रवीणेन तेजसानीते सपत्नान्नुदताम् मे सहस्वान् यर्थे कामय शर्म त्रिवरोधमुद्वब्रह्मकर्म वितरतमनतिव्याध्यम् कृतम् येन सपत्नान् परिवृङ्घ्येव परिवेनान् प्राणः पशवो जीवनमृणक्तो येन देवासूरान् प्राणोदन्तयेनेन्द्रो दस्योरथमन्तमो निराय तेन त्वम् काम मम ये सपत्नास्तानस्माल्लोकात् प्रणोदस्वदूरम् यदा देवासूरान् प्राणोदन्तयथेन्द्रो दस्योरथमन्तमो बाहे तथा त्वम् काम मम ये सपत्नास्तानस्माल्लोकात् प्रणोदस्वदूरम् कामो जज्ञे प्रथमो हीनम् देवाः वह्मितरो न वर्ज्याः तदस्तमसिज्जायाहम् विश्वाः महांस्तस्मै ते कामनमयित्रेणोऽपि यावतीन्यावाः पृथिवीरायण्णा यावदापश्यष्य गुर्यावदग्निः तदस्तमसिज्जायाहम् विश्वाः महांस्तस्मै ते कामनमयित्रेणोऽपि यावदेव्दिशः प्रदिशो विधुः चेर्यावदीराशाभिचक्षणादिवः ततस्तमसिज्जायान् विश्वास्तस्मै देवामनमयित्रेणोऽपि यावदेर्भृङ्गाजत्वः करुणो यावदेर्वृक्षसर्यो बभूव ततस्तमसिज्जायान् विश्वाः महास्तस्मै देवामनमयित्रेणोऽपि ज्यायाहम् निमिषतो विनिष्ठतो ज्यायाहम् समुद्रादधिकामन्यो ततस्तमसिज्जायाहम् विश्वः महांस्तस्मै देकामनमयित्रेणोमि न मे वातश्च न काममाप्नोति नाग्निः सौर्यो नोत चन्द्रमाः ततस्तमसिज्जायाहम् विश्वः महांस्तस्मै देकामनमयित्रेणोमि यास्ते शिवास्तन्वः कामभद्रायाभिः सत्यम् भारतयन्त्रेणीषे ताभिष्टमस्मान्नाभिसंवेशस्मान्यत्र पापेरपवेशयाधिजाः उपमिताहम् प्रतिमितामथो परिमिताः मुता शालाय विश्ववाराय लब्धानि विश्रेतामसि यत्ते लब्धम् विश्ववारे पाशो ग्रन्थिश्च यक्षरः बृहस्पतिरिवाहम् बलम् वाचा विश्रंसयामि तद् आयामसंवर्हग्रन्थेश्चकारते दृढान् परोंसि विद्वांसस्ते वेन्द्रेण विदामसि वंशानाम् तेलहनानाम् प्राणाहस्य तृणस्य च पक्षाणाम् विश्ववारेते लब्धानि विचेतामसि संरंशाणाम् बलदानाम् परिसञ्जल्यस्य च इदम् मानस्य पत्याः लब्धानि विचरितामसि यानि तेऽन्त
वेदूण्याम प्रदेतापत्रेण बुद्धिता तंबे भला हविर्दानमग्निशालं पत्नीनां सदानं सदा सदो देवानामसि ते विशाले अक्षोपापशंवितं दहस्राक्षं विशोभति अवरद्धमभीतं ब्रह्मणा विचृतामसि न्यस्त्वाजाले प्रतिगृह्णाति येन चासि मितात्मम् उभौ मानस्य पत्तितौ जीवतां जनदष्टि अमुत्रेणमागच्छता दृढा नद्धा परिष्कृता यस्यास्यङ्गमङ्गम् परस्परः यस्त्वाराले निमेवाय सङ्गभार वनस्पतिः प्रजायै चक्रे त्वाशाले परमेष्ठे प्रजापतिः नमस्तस्यै नमो दात्रे शालापदये चर्णिनः नमोऽग्नये प्रचलते पुरुषाय च नमः गोभ्यो अश्वेभ्यो नमो यच्छालायाम् विजायते विजाहवतिम् प्रजापतिनिधे पाशाम् श्रदामधि अग्निमन्तश्चादयति पुरुषान् पशुभिः सह विजाहवति प्रजापतिनिधे पाशाम् श्रदामधि अन्तराद्याम् च पृथिवीम् जयद्वस्तेन शालाम् प्रति गृह्णामि तनिमा यदन्तरिक्षम् रजसो विमानम् तत्कृन्वेह उदरम् सेवधिभ्याः तेन शालाम् प्रति गृह्णामि तस्मै ऊर्जस्वती पयस्वती पृथिव्याम् निमीता पिता विश्वान्नम् विभ्रति शाले माहिम् से प्रति गृह्णतः ृणैरावृतापलताम् वसाहनारात्रिः वशाला जगतो निवेशरि पिता पृथिव्याम् निष्ठसि हस्तिनीव पद्मतिः इतस्य ते विषेताम्यपि लब्धमवोर्नुवन् वरुणेन समुज्ञिताम् मित्रः प्रातर्विद्यतो ब्रह्मणाशालाम् निमीताम् धनिभिर्निमीताम् मिताम् इन्द्राग्निरक्षताम् शालाममृतौ सौम्यम् सदाः कुलायेधि कुलायम् कोशे कोशः समुज्जितः तत्र मर्तो विजायैरस्माद्विष्णम् प्रजायते याद्विपक्षा चतुष्पक्षा षट्पक्षा यानि मीयते अष्टापक्षाम् दशपक्षाम् शालाम् मानस्य पत्नीमग्निर्गर्भनिवासरे प्रतीतेम् त्वा प्रतीते शाले प्रेम्यहिंसते अग्निर्या आन्तरापश्चर्दस्य प्रथमात्मा इमा आवप्रभराङ्गयक्ष्मालक्ष्मणाशरेः दृढानुमप्रतीणाम् यमृतेन सहाग्निना मानः पाशम् प्रदीपतो गुरुर्भारो लघुर्भव वधोमीमर्ताशाले यत्र कामम् भरामसि प्राच्यादिशश्चालाया नमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः दक्षिणाया दिशश्चालाया नमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः प्रतीच्यादिशश्चालाया नमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः उदीच्चादिशश्चालाया नमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः ध्रुवायादिशश्चालाया नमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः ऊर्ध्वायादिशश्चालाया नमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः दिशो दिशश्चालाया नमो महिम्ने स्वाहा सहस्रस्तेषदेकवः पयस्मान् विश्वाः रूपाणि वक्षणाः सुबिभ्रत् भद्रम् दात्रे यजमानाय शिक्षम् वार्षस्पत्यपुस्त्रियस्तन्तु मातान् अपायो अग्रे प्रतिमा बभूव प्रभोः सर्वस्मै पृथिवीव देवी पिता मत्सानाम् पतिरज्ञानाम् साहस्रे कोषे अपि न कृणोतु
ಪುನಃಂತರ್ವಾಂಸ್ಥವೇರಪ್ಪಯಸ್ವಾನ್ವಸಕ್ಕಬಂಧವೃಷೋಭಿ ತವೀಂದ್ರಾಯ ಪತಿವೃದ್ಧೇವಾನೇಹುತಮಗ್ನಿರ್ವಾಹದು ಜಾತವೇದಾಃ ಪಿತಾವತ್ಸಾನಾಂ ವದೇನಜ್ಞಾನಾಮಸೋ ಪಿತಾಮಹತಾಂ ಗರ್ಗರಾಣಾಂ ವತ್ಸೋ ಜರಾಯು ಪ್ರತಿಧೃಗ್ನೇಯೋಷ ಆಮಿಕ್ಷಾಘೃತಂ ತದ್ವಸ್ಯೇದಾಃ ದೇವಾನಾಂ ಭಾಗವೋಪನಾರಣೇಶೋ ಓಪಾಂ ಸಪೋಷಧೀನಾಂ ಘೃತಸ್ಯ ಸೋಮಸ್ಯ ಭಕ್ಷಮಾ ವೃಣೀತ ಶಕ್ರೋ ಬೃಹನ್ನದ್ರೀರಭವದ್ಯಕ್ಷರೀರಂ ಸೋಮೇನ ಪೂರ್ಣಂ ಕಲಶಂ ವಿವರ್ಷಿತಷ್ಟಾ ರೂಪಾಣಾಂ ಜರಿತಾ ಪಶೂನಾಂ ಶಿವಾಸ್ತೆ ಸಂತ ಪ್ರಜಾನಿಖಯಾ ನಿಮಾನ್ಯಾ ಆಸ್ಮಭ್ಯಂ ಸ್ವಧಿತೇ ಯಚ್ಛೇಲಾಮೋಃ ಆಜ್ಯಂ ವಿಭರ್ತಿ ಕೃತಮಸ್ಯ ರೇತಸ್ಸಾಹಸ್ರಕೋಶಸ್ತಮೋ ಯಜ್ಞಮಾಹುಃ ಇಂದ್ರಸ್ಯ ರೂಪವೃಷಭೋಪಸಾರಣಸ್ಥೋ ಅಸ್ಮಾನ್ ದೇವಾ ಶಿವಹೇತೋ ದತ್ತಃ ಇಂದ್ರಸ್ಯೌಜೋ ವರುಣಸ್ಯ ಬಾಹೋ ಅಶ್ವಿನೋರಂಧೌ ಮರುತಃ ವಿಜಂ ಖಗುತ ಬೃಹಸ್ಪತಿಂ ಸಂಭೃತ ವೇದಮಾಹುರ್ಯೇ ಧೀರಾಃ ಕವಚೋ ದೇವನೀಷಿಣಃ ದೈವೇರ್ವಿಷಪ್ಪಯಸ್ಮಾನಾದಿಗ್ಮಾಮಿಂದ್ರಂ ತಾಂ ಸಹಸ್ವಂತಮಾಹು ಸಹಸ್ರಂ ತದೇಕ ಮುಖಾ ದದಾತಿಗೋ ಬ್ರಾಹ್ಮಣ ಶಮಃ ಜುಹೋತಿ ಬೃಹಸ್ಪತಿ ಸವಿತಾ ದೇವಯೋ ದಧೋತ್ತಷ್ಟುರ್ವಾಜೋ ಪರ್ಯಾತ್ಮತಾಧೃತಃ ಅಂತರಿಕ್ಷೇ ಮನಸಾ ತ್ವಾ ಜುಹೋಮಿ ಪರಿಷ್ಠೇ ದ್ಯಾವಾ ಪೃಥಿವೀ ಉಭೇಸ್ತಾ ಇಂದ್ರ ಇವ ದೇವೇಶ್ವೇತಿ ದಿವಾವರ್ತತೆ ತಸ್ಯಾಂಗಾನಿ ಬ್ರಹ್ಮಾದಂ ಭಗಸ್ಯಾಸ್ತಾಮನೋವೃಜೌ ಅಷ್ಟೀವಂತಾ ವಬ್ರವೀನ್ ಮಿತ್ರೋ ಮೈತೌ ಕೇವಲಾಪಿತಿ ಬಸದಾಧೀನಾದಿತ್ಯಾನಾಂ ಶ್ರೋಣೀ ಆಸ್ತಾಂ ಬೃಹಸ್ಪತೇ ಪುಚ್ಛಂ ವಾತಸ್ಯ ದೇವಸ್ಯ ತೇನ ದೋಹಾತ್ಯೋಷಧೀಃ ಗುದಾಸಂಸಿನಿ ಬಾಲ್ಯಾ ಸೂರ್ಯಾರಾಸ್ಪಚಮಬ್ರುವನ್ ಉತ್ಥಾತುರಬ್ರವನ್ಮದರ್ಷಮಯನ್ ಕ್ರೋಢಾಧೇಜ್ಯಾಮಿ ಶಂಸಸ್ಯ ಹೋಮಸ್ಯ ಕಲಶೋ ಧೃತಃ ದೇವಾ ಸಂಗತ್ಯಯತ್ಸರ್ವರ್ಷಭಂ ಜಗಲ್ಪಯನ್ ತೇ ಗುಷ್ಠೀಕಾ ಸರಮಾಲಿ ಪೂರ್ಣೇಭ್ಯೋ ಅನರುಷಭಾನ್ ಓರಧ್ಯಮಸ್ಯ ಕೀಟೇಭ್ಯಶ್ವವರ್ತೇಭ್ಯೋ ಅಧಾರಯನ್ ಶೃಂಗಾಭ್ಯಾಮಿಲಕ್ಷಿಹ್ಯವರ್ತಿಂಹಂತಿ ಚಕ್ಷೂಷಾ ಶೃಣೋತಿ ಭದ್ರಂ ಕರ್ಣಾಭ್ಯಾಂ ಗವಾಮ್ಯಪ್ವತಿರಜ್ಞ ಶತಜಾಜಂ ಸಜನೇನೈನಂದುನ್ವಂತ್ಯಗ್ನಜಾಃ ಜಿನ್ವಂತಿ ಶ್ವೇತಂ ದೇವಾಯೋ ಬ್ರಾಹ್ಮಣರ್ಷಭವಾಃ ಜುಹೋತಿ ಬ್ರಾಹ್ಮಣೇಭ್ಯ ಋಷಭಂ ದತ್ವಾ ವರೀಣೃಣುತೇ ಮನಃ ಪುಷ್ಟಿಂ ಸೋ ಅಜ್ಞಾನಾಂ ಸ್ವೇ ಗೋಷ್ಠೇವ ಪಶ್ಯತೆ ಗ್ರಾಮ ಸಂತ ಪ್ರಜಾ ಸ್ವಂತಸೋ ಅಸ್ತು ತನೋ ಬಲಂ ತತ್ಸರ್ವೇ ಮನೋಮನ್ಯಂತಾಂ ದೇವಾರ್ಷಭದಾಜಿನೇ ಅಯಂ ವಿಮಾನಾರೀಂದ್ರ ನಿದ್ರಜಿಂದ್ರಾದುಚೇತನೇ ಅಯಂ ಧೇನುಂ ಸುಧುಖಾಂ ನಿತ್ಯವತ್ಸರಂ ನಶಂ ದುಹಾಂ ವಿಪಶ್ಚಿತಂ ಬಲೋ ದಿವಃ ವಿಷಂಗೋ ನಭೋ ವಜೋಧ ಐಂದ್ರಶ್ಚುಷ್ಮ ವಿಶ್ವರೂಪೋ ನಾಗಂ ಆಯುರಸ್ಮಭ್ಯಂ ದಧತ್ ಪ್ರಜಾಂಚ ರಾಜಶ್ಚ ಕೋಶೈ ಅಭಿನಸ್ತಜತಾ ಉಪೇಹೋಪರಪಂಚನಾಸ್ತಿಂ ಗೋಷ್ಠಮುಪರಪಂಚನಃ ಉಪರ್ಷಭಸ್ಯೇತಮುಪೇಹಂ ಗತವ ವೀರ್ಯಂ ಏತಂ ಭೋಜುವಾಹನಂ ಪ್ರತಿ ದಗ್ಧೋಗ್ರತೇನ ಕ್ರೀಡಂತಿ ಶ್ಚರತವಶಾಂಬನು ಬಾಣೋಹಾದಿಷ್ಟಜನುಷಾ ಸುಭಾಗ ರಾಯಶ್ಚ ಕೋಶೈರಭಿರಸ್ತಜಧ್ವಾಂ ಏತಮಾರಭಸ್ವ ಸುಕೃತಾಂ ಲೋಕಮಪಿ ಗಚ್ಛತು ಪ್ರಜಾನನ್ ತೀರ್ತ್ವಾ ತಮಾಂ ಶಿವಗುಧಾ ಮಹಾನ್ ಯಜೋರಾಗಮಾಕ್ರಪದಾಂ ತೃತೀಯಂ ಇಂದ್ರಾಯ ಭಾಗಂ ವರಿದ್ವಾನಯಾಂ ಯಸ್ಮಿನ್ ಯಜ್ಞೇ ಯಜಮಾನಾಯ ಸೂರ್ಯಂ ಯೇನ
द्विषन्यरुतान्द्रभस्वानागतो यजमानशरीराः प्रपदोगादिग्धिश्चरितम् यश्च शुद्रैः शफैराक्रमताम् प्रजानन् तेर्त्वा तमाहम् शिवबुधा विपश्यन् न जो नाकमाक्रमताम् तृतीयम् अनुच्छश्यामेन त्वचर्वेताम् वीशस्तर्यतामर्वादिरामाभिवंसाः माविन्द्रोः परुषकल्पजैनम् तृतीयेनाके अधिविश्रजैनम् विचाकुम्भे मध्यग्नौ श्रयाम्यासिम् चोदकमवधेह्येनम् पर्यादत्ताग्निराशमितान श्रुतो गच्छतु सुकृतायत्र लोकः परिचेदप्तास्तप्ताच्चरोनाकम् तृतीयम् अग्नेरग्निरदिशम् बभोविधज्योतिष्मन्तमभिलोकम् जनयितम् अजो अग्निरजमुज्योतिराहुरजम् देवता ब्रह्मणे देवाहो अजस्तमाम् शपहन्ति दूरमस्मिल्लोके षद्दधानेन दत्तः पञ्चोदनः पञ्चधा विक्रमदामाक्रंशमानस्त्रीणि ज्योतिहिंषि नीराणाम् सुकृताम् प्रेहि मध्यम् तृतीयेनाके अधिविश्रजस्व अजारोह सुकृताम् यत्र लोकस्य लभो न चत्तोति दुर्गान्येषः पञ्चोदरो ब्रह्मणे दीयमानः सदातारम् तृप्त्या तर्पयाति अजस्त्रीनागेत्रि दिवेत्रि पृष्ठे नागस्य पृष्ठेन दिवांसम् दधाति पञ्चोदरो ब्रह्मणे दीयमानो विश्वरूपाधेनुः का मधुखास्येकाः एतद्वो ज्योतिःपितरस्तृतीयम् पञ्चोदरम् ब्रह्मणे जम् ददाति अजस्तमाम् शपहन्ति दूरमस्मिल्लोके शब्दधानेन दत्तः नीराणाम् सुकृताम् लोकमेत्सन् पञ्चोदरम् ब्रह्मणे जम् ददाति संव्याप्तिमभिलोकम् जनयितम् जीवोऽस्मभ्यम् प्रतिगृहीतोऽस्तु अजोऽस्याग्नेर्निष्टशोकाग्निप्रो विप्रस्य सहसो विपश्चित् इष्टम् पूर्तमभिर्वोर्तम् वषट्कृतम् तद्देवाले दुषक्कल्पयन्तु अमोतम् वासो दद्याद्धिरण्यमभिदक्षिणाम् तथा लोकान् समाप्नोति ये दिव्याले च पार्थिवाः एतास्त्वाजोपयन्तु धाराः सौम्या देवीर्घृतमृष्टा मधुश्च्युताः सभान पृथिवी पद्याम् नाकस्य पृष्ठेधि सप्तरश्मौ अजोऽस्य च सर्गोऽधित्वया लोकमङ्गीरः प्राजानन् तल्लोकम् पुण्यम् प्रज्ञेयम् येवासहस्रम् महदिनेनान्ये सर्ववेदसम् तेने मै यज्ञम् नामहस्मद्देवेषु गन्तवे अजः पक्वः स्वर्गे लोके दधाति पञ्चौरनो निर्णेतिम् बाधमानः तेन लोकान् सूर्यवतो जलेम यम् ब्राह्मणे दधेयम् च विक्षुजा विप्रषबोदनानामजस्य सर्वम् ददग्ने सुकृतस्य लोके जानीतान्नः सङ्गमनेपथीना अजो वा इदमङ्गे व्यक्रमदयमो पृष्ठम् अन्तरिक्षम् मध्यम् दिशः पार्श्वे सर्वन्द्रो कुक्षी सत्यम् चद्रम् च चक्षुषे विश्वम् सत्यम् श्रद्धा प्राणो विराक्षिराः एष वा अपरिमितो यज्ञो निरजः पञ्चोदरः अपरिमितमेव यज्ञमाप्नोत्यपरिमितम् लोकमबन्धे योऽयम् पञ्चोदरम् दक्षिणा ज्योतिषम् ददाति नास्यास्ति लिङ्गान्नवज्ञो निर्धरेत् सर्वमेनम् समादानेदमीनम् प्रवेधरेत् इदमीदमेवास्य रूपम् भवति देवीनम् सङ्गमयति इषम् महवोर्जमस्मै दुहेयो ओदम् पञ्चोदरम् दक्षिणा ज्योतिषम् ददाति पञ्च रुक्मा पञ्च नवा निवस्ता पञ्चास्मै देवः कामनु
सुखा भवन्ति योऽयं पञ्चोदरं दक्षिणा ज्योतिषं ददाति पञ्च रुक्मा ज्योतिरस्मै भवन्ति वर्णवासां शन्मे भवन्ति स्वर्गं लोकमश्नुते योऽयं पञ्चोदरं दक्षिणा ज्योतिषं ददाति या पूर्वं पतिं नीत्वा धान्यं विन्दते परम् पञ्चोदनं च रावदं ददातोऽनवियोषदः समानलोको भवति पुनर्भुवापरः पतिः योऽयं पञ्चोदनं दक्षिणा ज्योतिषं ददाति अनुपूर्ववत्सां धेतुमनड्वापुरवर्गणम् वासोऽहिरण्यं दत्त्वा देयं आत्मानं पितरं पुत्रं पौत्रं पितामहं जायाञ्जनित्रे मातरं ये प्रियास्तानुपह्वरे यो वै नैदाघन्नामर्तुं वेद एष वै नैदाघोनामर्तुं यदः पञ्चोदरः निर्वाद्रेयस्य भ्रातुं यस्य श्रियं दहति भवत्यात्मना योऽयं पञ्चोदरं दक्षिणा ज्योतिषं ददाति यो वै कुर्वन् तन्नामर्तुं वेद कुर्वतीं कुर्वते देवाप्रियस्य भ्रातृव्यस्य श्रियमादत्ते एष वै कुर्वन्नामर्तुर्यदः पञ्चोदरः देवाप्रियस्य भ्रातृव्यस्य श्रियं दहति भवत्यात्मना योऽयं पञ्चोदरं दक्षिणा ज्योतिषं ददाति यो वै संयन्तं नामर्तं वेद संयतीं संयते देवा प्रियस्य भ्रातृव्यस्य श्रियमादत्ते एष वै संयन्नामर्तं यदः पञ्चोदरः देवा प्रियस्य भ्रातृव्यस्य श्रियं दहति भवत्यात्मनः योऽयं पञ्चोदरं दक्षिणा ज्योतिषं ददाति यो वै बिम्बन्तं नामर्तुं वेद बिम्बतीं बिम्बते देवाप्रियस्य भ्रातृव्यस्य श्रियमादत्ते एष वै बिम्बन्नामर्तं यदः पञ्चोदरः देवाप्रियस्य भ्रातृव्यस्य श्रियं दहति भवत्यात्मनः योऽयं पञ्चोदरं दक्षिणा ज्योतिषं ददाति यो वा उद्यन्तं नामर्तं वेद उद्यते उद्यते प्रियस्य भ्रातृव्यस्य श्रियमादत्ते एष वा उद्यन्नामर्तो यदः पञ्चोदरः देवा प्रियस्य भ्रातृव्यस्य श्रियं दहति भवत्यात्मना योऽयं पञ्चोदरं दक्षिणा ज्योतिषं ददाति यो वाभिवर्णावर्तं वेद अभिवन्ति देवा प्रियस्य भ्रातृव्यस्य श्रियमादत्ते एषाभिवर्णावर्तं यदः पञ्चोदरः देवा प्रियस्य भ्रातृव्यस्य श्रियं दहति भवत्यात्मना योऽयं पञ्चोदरं दक्षिणा ज्योतिषं ददाति अजं च पदद पञ्चोदरनाय सर्वादिसहस्रं मनसः सद्रीजे सां दर्देधा प्रतिगृह्णन्तु तदेतम् तास्ते रक्षन्तु तव तुभ्यमेतं ताभ्याज्यं मणिरञ्जोभिः